श्री गुरुभ्यो नमः। माया कल्पित मातृता मुख मृषा द्वैत प्रपंचाश्रय सत्य ज्ञान सुखात्मक श्रुति शिखोत्थाखंड धीगोचर मिथ्या बंध विधूनन परमानंदकतात्मक मोक्षं प्राप्त स्वयं विजयते विष्णुर्विकल्पोज्जित। दृश्यत्व हेतोः स्वरूपं वृत्तिव्याप्यत्वं चिद्विषयत्वं वृत्तिव्याप्यत्वमेव द्वेधा परिष्कृतं सप्रकारक वृत्तिविषयत्वं इत्येकं शब्दाजन्य वृत्तिविषयत्वं इत्यपरं फलव्याप्यत्वं त्यक्तं कदाचित् कथञ्चित् चिद्विषयत्वं इत्यस्य चिद्विषयत्वं इति स्वरूपं स्वीकृत्य तदपि योजितम्। अनन्तरं स्वव्यवहारे स्वातिरिक्त संविदपेक्षा नियति तदपि जातम्। अन्तिमम् अस्वप्रकाशत्वम् अत एव अस्वप्रकाशत्वं दृश्यत्वम् अपि साद् अपि हेतुः अस्वप्रकाशत्वं दृश्यत्वम् इत्यपि सम्यगेव उच्यते। कथं सामान्यतः परिशील्यमाने ब्रह्मैव स्वप्रकाशम् अन्यत् सर्वम् अस्वप्रकाशमस्ति एवञ्च अस्वप्रकाशत्वं दृश्यत्वम् इत्युक्ते ब्रह्म भिन्ने सर्वत्र आगच्छति असत्यपि भवति वा इति द्रष्टव्यं तर्हि तद्वारणाय विशेषणं देयं स्यात्। स्वप्रकाशत्वं हि स्वापरोक्षत्वे स्वातिरिक्त अनपेक्षत्वम् इति परिष्कारः क्रियते। स्वप्रकाशत्वं हि स्व अपरोक्षत्वे स्वातिरिक्त अनपेक्षत्वं स्वस्य अपरोक्षत्वाय स्वातिरिक्तं नापेक्षते एवञ्च स्वयमेव अपरोक्षस्वरूपं यत् तत्रैव इदं सिद्ध्यति। इदम् एवं यदा निर्वचनं क्रियते तत्र प्रमाणं वक्तव्यं तदुच्यते यत्साक्षादपरोक्षाद् ब्रह्म इति श्रुतेः। साक्षादपरोक्षत्वम् अन्यद्वारा अपरोक्षत्वं न साक्षादेव स्वयमेव अपरोक्षस्वरूपम् इति कृत्वा एतादृशं परिष्कारं कर्तुं शक्नुमः। तथा च अन्य अनधीन अपरोक्षत्वं पर्यवस्यति अन्य अनधीन अपरोक्षत्वं स्वप्रकाशत्वं तन्निरूपित भेदवत्वं हेतुः तन्निरूपित भेदवत्वं दृश्ये प्रपंचे अस्ति स्वप्रकाशभिन्नत्वम् अस्ति अन्य अनधीन अपरोक्षभिन्नत्वं तच्च नित्यपरोक्षे अन्याधीनापरोक्षे च घटादौ अस्ति इति न असिद्धिः। नित्यपरोक्षे नित्यपरोक्षं नाम गुरुत्वादिकं सर्वदा परोक्षं सर्वदा परोक्षं तत्रापि अन्य अनधीन अपरोक्षभिन्नत्वम् अस्ति यतः नित्यपरोक्षत्वाद् अपरोक्षभिन्नत्वमस्ति। घटादौ तु यद्यपि परोक्षत्वं नास्ति अपरोक्षत्वमेव वर्तते परन्तु अन्य अधीन अपरोक्षत्वमेव वर्तते न तु अन्य अनधीन अपरोक्षत्वं तस्माद् अन्य अनधीन अपरोक्षभिन्नत्वं घटादावपि लभ्यते इति कृत्वा
नित्य परोक्षे अन्यानधी अन्याधीन परोक्षे अन्याधीना परोक्षे च घटादीनां यद्यपि अपरोक्षत्वं परंतु अन्याधीनम अपरोक्षत्वं न तु अन्यानधीनम् अतः भेदसिद्धिः विशिष्ट भेदसिद्ध्यति घटादावस्ति इति न सिद्धिः। इदानीम् एका शंका क्रियते न च ब्रह्मणोपि ब्रह्म प्रतियोगिक काल्पनिक भेदवत्वात् तत्र व्यभिचारः ब्रह्मणि व्यभिचारः भवति इति शंका कथं ब्रह्मणि व्यभिचारः मिथ्यात्वाभावति ब्रह्मणि अन्य अनधीन अपरोक्ष भिन्नत्वमस्ति वा अन्य अनधीन अपरोक्षत्वमेव खलु अस्ति ब्रह्मणि कथं व्यभिचारः इति प्रष्टव्यं तदा सः वदति काल्पनिक भेदवत्वम् अस्ति कस्यचित् भ्रमः ब्रह्म स्वप्रकाशं न इति भ्रमो भवति वस्तुगतिः काचित् भवतु भ्रमस्तु भवति बौद्धस्य भ्रमो भवति ब्रह्म स्वप्रकाशं न इति भ्रमः स्वप्रकाशत्वं नाम अन्य अनधीन अपरोक्षत्वं भ्रम कीदृशः स्वप्रकाशं न इति भ्रमः भ्रमे विषयस्तु भेद एव यतो हि स्वप्रकाशभेदः ब्रह्मणि कस्यचित् भ्रान्त्या गृह्यते तर्हि भ्रान्तिविषयीभूतः कश्चन भेदः आयाति खलु काल्पनिकभेदः भ्रान्तेरपि विषयापेक्षा अस्ति एवञ्च बौद्धादीनां यो भ्रमः ब्रह्म स्वप्रकाशं न ब्रह्मापि अन्य अनधीन अपरोक्षं न इति भ्रमः तादृशभ्रमविषयीभूतकाल्पनिकभेदवत्वं ब्रह्मण्यस्ति इति कृत्वा ब्रह्मणि व्यभिचारः इति अस्तु व्यभिचारवारणाय अकाल्पनिकभेदवत्वं निवेशयामः स्वरूपे काल्पनिकभेदस्तु आयातु नाम अकाल्पनिकभेदवत्वं निवेशयामः इदानीं दोषो नास्ति इति न मन्तव्यम् अकाल्पनिकभेदः इति कश्चित् अद्वैतिनां मते नास्ति एव अप्रसिद्धः अकाल्पनिकभेदस्तु अप्रसिद्धः सर्वस्यापि भेदस्य काल्पनिकत्वात् इदानीं वस्तुगत्या किं कर्तव्यं किमपि नास्ति अकाल्पनिकत्वम् अकाल्पनिकभेदो नास्ति सम्यगेव परन्तु किं कर्तव्यं धर्मी समसत्ताकभेदः निवेशनीयः अकाल्पनिकत्वेपि रीतिद्वयं काल्पनिकत्वेपि रीतिद्वयमस्ति खलु व्यावहारिकं प्रातिभासिकं चेति व्यावहारिकभेदो न आयाति यतोहि ब्रह्म स्वप्रकाशं न इति व्यवहारस्तु न प्रामाणिकः अप्रामाणिकः खलु सः प्रमाणसिद्धो यो भेदः सः खलु व्यावहारिकभेदः इत्युच्यते इति वक्तुं शक्यते वा तदपि न शक्यते यतोहि धर्मिसमसत्तागभेदो नाम इदानीं ब्रह्मसमसत्तागभेदः अप्रसिद्धः अन्यत् किञ्चित् आदाय वक्तव्यं तस्मात् किं कर्तव्यमिति विचारः अत्र प्रचलति न च ब्रह्मणोऽपि ब्रह्मप्रतियोगिककाल्पनिकभेदवत्वात् तत्र व्यभिचारः अकल्पितभेदस्य क्वापि असिद्धत्वात् इति वाच्यम् अकल्पितभेदं निवेशयितुं न शक्नुमः तस्य असिद्धत्वात् इति न च वाच्यं तद्भेदस्य अन्याधीनापरोक्षत्वरूपधर्म अनिरूपितत्वात् इति खण्डनं इदम् किं खण्डनं कृतं यं भेदमादाय भवता व्यभिचारः आपाद्यते तस्य भेदस्य अन्य अनधीन अपरोक्षत्वरूपधर्म अनिरूपितत्वात् इत्यस्य अयमाशयः तत्र स्वप्रकाशत्वावच्छिन्न अनियोगितागभेदः अस्माभिः हेतु क्रियते प्रतियोगितावच्छेदकं स्वप्रकाशत्वं न अनियोगितावच्छेदकं स्वप्रकाशत्वं गृहीत्वा हेतुनिरूपणं वयं कुर्मः इत्याशयः एवञ्च स्वप्रकाशं न इति यो भेदः स्वप्रकाशत्वावच्छिन्न अनियोगितागभेदः हेतौ प्रवेश्यते इत्याशयः स्वप्रकाशत्वावच्छिन्न अनियोगितागभेदः प्रपञ्चे सर्वत्र आयाति स्वप्रकाशः घटो न स्वप्रकाशः पटो न एवं रूपेण
जागतिकेषु सर्वेषु पदार्थेषु यत्कोपि पदार्थः गृह्यतां प्रपञ्चान्तर्गतः अन्तर्गतः तत्र स्वप्रकाशं घटो न स्वप्रकाशः पटो न इत्येवं रूपेण भेदः गृह्यते एवञ्च स्वप्रकाशत्वावच्छिन्न अनुयोगिताकः यः भेदः तत् प्रतियोगित्वं हेतुः स्वप्रकाशत्वावच्छिन्न अनियोगिताकभेदप्रतियोगित्वं हेतुः इदं च प्रपञ्चे सर्वत्र लभ्यते स्वप्रकाशं घटो न इत्येवं भेदं स्वीकृत्य सर्वत्र योजनीयं तथा च स्वप्रकाशत्वावच्छिन्न अनियोगिताकभेदप्रतियोगित्वं हेतुः इदं प्रपञ्चे सर्वत्र लभ्यते ब्रह्मणि आयाति वा इति द्रष्टव्यं ब्रह्मणि न आयाति यतोहि स्वप्रकाशं त्वावच्छिन्न अनियोगिताकभेदप्रतियोगित्वं ब्रह्मणि कदा आयाति स्वप्रकाशं ब्रह्मणा इति भेदः ग्राह्यः सः गृहीतुं न शक्यते यतोहि एवमस्ति स्वप्रकाशं ब्रह्मणा इति भेदम् आदाय खलु आक्षेपकृतः काल्पनिकभेदविवक्षया काल्पनिकभेदमादाय कुतः न आयाति इति प्रष्टव्यं पूर्वपक्षिणा तत्र एवं समाधानम् उच्यते यः भेदः ब्रह्मणि वर्तते सः स्वप्रकाशत्वावच्छिन्न अनुयोगिताको न भवति इति किमर्थम् इत्युक्ते भवता किं कर्तव्यं स्वप्रकाशपदेन स्वप्रकाशं ब्रह्म न इत्येवं भेदं यः चिन्तयति तेन किम् आलोच्य एवं चिन्तनीयम् इत्युक्ते स्वप्रकाशपदेन ब्रह्मप्रतियोगिककाल्पनिकभेदवान् कः गृह्यते इति प्रश्नः स्वप्रकाशं ब्रह्मण इति वदता भवता स्वप्रकाशपदेन किं गृह्यते इत्युक्ते ब्रह्मप्रतियोगिककाल्पनिकभेदवान् कश्चन गृह्यते इति वक्तव्यं सः कः काल्पनिकभेदवान् जीवो वा ईश्वरो वा ग्राह्यः तस्यैव खलु स्वप्रकाशत्वं सिद्धमस्ति इत्युक्ते स्वप्रकाशपदेन ग्रहीतुं योग्यः कश्चन अनुयोगी वक्तव्यः इदानीं चैतन्यात्मकत्वेन व्यवह्रियमाणाः त्रयः पदार्थाः भवन्ति इति चिन्तयामः अस्मिन् शास्त्रे शुद्धं ब्रह्म जीवः ईश्वरश्च जीवः ईश्वरः शुद्धं ब्रह्म एते स्वप्रकाशपदार्थाः इत्येवं शास्त्रे व्यवहर्तुं शक्यन्ते काल्पनिकभेदमादाय एतेषां काल्पनिकभेदो भवतु क्लेशो नास्ति ईश्वरः जीवो न काल्पनिकभेदः अस्ति सम्यक् तर्हि स्वप्रकाशं ब्रह्म न इति वदता अनुयोगी निर्दिश्यते खलु स्वप्रकाशम् इत्यनेन सः कः गृह्यते स्वप्रकाशत्वेन रूपेण काल्पनिकभेदवान् जीवो वा ईश्वरो वा ग्राह्यः अन्यः कोऽपि ग्रहीतुं न शक्यते घटः ग्रहीतुं न शक्यते यदा घटस्य स्वप्रकाशत्वं नास्ति यस्य स्वप्रकाशत्वं केनचित् प्रमाणेन सिद्धं तत् खलु ग्राह्यं यद् बौद्धो वा यः कोऽपि वा भवतु स्वप्रकाशम् इत्यनेन किञ्चित् ग्राह्यं स्वप्रकाशत्वेन प्रमाणसिद्धं किञ्चित् अनियोगित्वेन ग्राह्यं तद् गृहीत्वा भेदो वक्तव्यः अन्ततो गत्वा किं भवति आत्मा जीवात्मा ईश्वरः कश्चन ग्राह्यः ईश्वरो नाङ्गीक्रियते चेत् जीवात्मा गृह्यतां सो वा ग्राह्य सः वा ग्राह्यः तर्हि जीवो वा ईश्वरो वा यदा गृह्यते तदा अयं स्वप्रकाशत्वावच्छिन्न अनियोगिताकभेदो न भवति यतोहि स्वप्रकाशं ब्रह्मण इति भेदः न वक्तुं शक्यते किन्तु जीवः विशिष्यग्राह्यः जीवत्वेन रूपेण ग्राह्यः तदा एव अयं भेदः व्यवहर्तुं शक्यते तर्हि जीवत्वावच्छिन्न अनियोगिताकः अयं भेदो भवति न तु स्वप्रकाशत्वावच्छिन्न अनियोगिताकः अथवा ईश्वरस्य ग्रहणे ईश्वरत्वावच्छिन्न अनियोगिताकः सः भेदो भवति न तु स्वप्रकाशत्वावच्छिन्न अनियोगिताकः इति कृत्वा अनियोगितावच्छेदकं कथमपि स्वप्रकाशत्वं न भवति अतः स्वप्रकाशत्वेन रूपेण ब्रह्मभेदस्य किमर्थम् इत्युक्ते स्वप्रकाशत्वेन रूपेण ब्रह्मभेदस्य कुत्रापि चैतन्ये वक्तुम् अशक्यत्वात् स्वप्रकाशत्वेन रूपेण भेदः न वक्तुं शक्यते जीवत्वेन रूपेण जीवरूपं वस्तु ब्रह्मण इत्येव वक्तुं शक्यते काल्पनिकभेदमादायापि ईश्वररूपं वस्तु ब्रह्मण इत्येवं काल्पनिकभेदमादाय वक्तुं शक्यते स्वप्रकाशं ब्रह्मण इत्येवं भेदः ग्रहीतुं न शक्यते इति कृत्वा दोषो नास्ति इति आशयेन परिहरति आचार्यः तद्भेदस्य अन्य अनधीन अपरोक्षत्वरूपधर्म अनिरूपितत्वात्
अयम आशयः कथम् आगतः इति पश्यतु जीवत्वे जीवत्व ईश्वरत्वादि रूपस्य अन्यस्यैव धर्मस्य तन्निरूपकत्वात् भेदनिरूपकत्वात् अनियोगिता भेदीय अनियोगितावच्छेदकत्वादि तर्थः इति समाप्तम्। एवं च अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वाभावरूपं दृश्यत्वमपि हेतुः इति। एवञ्च अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वाभावरूपं दृश्यत्वमपि हेतुः। तत्र स्वप्रकाशत्वम् इत्यस्य इदमपि एकं स्वरूपं भवति। अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वं स्वप्रकाशत्वम्। एवञ्च एतादृशं स्वप्रकाशत्वम् यदा निवेश्यते तर्हि अपरोक्षत्वे सति अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वरूपं स्वप्रकाशत्वं तदभावः अस्वप्रकाशत्वम् इत्यपि अस्वप्रकाशत्वम् इत्यस्य हेतोः स्वरूपं वयं निर्वक्तुं शक्नुमः इत्याशयः। इदं स्वरूपं पूर्वमेव निरुक्तम्। अवेद्यत्वम् अपरोक्षव्यवहारयोग्यत्वम् इति दलद्वयम्। अवेद्यत्वं नाम फलाव्याप्यत्वम् इत्यर्थः। फलं नाम भग्नावरणचैतन्यम् इत्यर्थः। फलं नाम भग्नावरणचैतन्यम् इत्यर्थः। एवञ्च भग्नावरणचैतन्य अविषयत्वे सति अपरोक्षव्यवहारयोग्यत्वं दृश्यत्वम्। अपरोक्षव्यवहारयोग्यत्वं स्वप्रकाशत्वं तदभावः अस्वप्रकाशत्वम् इत्यागतम्। दलद्वयं किमर्थम् इत्यादिकं स्वप्रकाशत्वलक्षणे किमर्थं दलद्वयम् इति इत्यपि चिन्तितमेव। तत्र सामान्यतः एवम् उच्यते अवेद्यत्वमात्रोक्तौ नित्यपरोक्षे धर्माधर्मादौ अतिव्याप्तिः। स्वप्रकाशत्वलक्षणस्य नित्यपरोक्षे धर्माधर्मादौ गुरुत्वादौ अवेद्यत्वमस्ति। कथम् अवेद्यत्वं? फलाव्याप्यत्वम् अवेद्यत्वं। फलाव्याप्यत्वम् अस्ति तत्र, भग्नावरणचैतन्यं तत्र नास्ति। विषयावच्छेदेन अज्ञानावरण अज्ञानस्य नाशो नास्ति। विषयावच्छेदेन यदि अज्ञाननाशो भवति तर्हि वस्तुनः अपरोक्षप्रतीतिर्भवति, तन्नास्ति। यद्यपि विषयावच्छेदेन तत्र अज्ञानावरणमस्ति, तस्य भङ्गो नास्ति इति। तस्मात् भग्नावरणचैतन्यविषयत्वं विषयत्वरूपं फल वेद्यत्वं फलव्याप्यत्वरूपं वेद्यत्वं तत्र नास्ति। तस्मात् अवेद्यत्वं कुत्र वर्तते? नित्यपरोक्षेषु वर्तते, नित्यपरोक्षपदार्थेषु वर्तते। तत्र स्वप्रकाशत्वं मा भूत् इत्येतदर्थं द्वितीयं दलम् अपरोक्षव्यवहारयोग्यत्वम् इति। नित्यपरोक्षेषु अपरोक्षव्यवहारयोग्यत्वाभावात् तत्र नातिव्याप्तिः इति। अपरोक्षव्यवहारयोग्यत्वमात्रोक्तौ घटादौ अस्ति इति कृत्वा घटादौ स्वप्रकाशत्वस्य अतिव्याप्तिः, तद्वारणाय अवेद्यत्वं निवेशितम् इति। एवं रीत्या अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वं स्वप्रकाशत्वम् इति परिष्कृत्य स्थापितमस्ति। एतदुपरि पूर्वपक्षिणा आशङ्का कृता, एवं परिष्कारे कृते सत्यपि शुक्तिरूप्यादौ सुखादौ च अतिव्याप्तिर्भवत्येव। शुक्तिरूप्यादौ साक्षिवेद्ये सुखादौ च, शुक्तिरूप्यमपि साक्षिवेद्यं, सुखञ्च साक्षिवेद्यं, सुखादिकञ्च साक्षिवेद्यं ज्ञातैकसत्ताकं। तत्रापि अवेद्यत्वं नास्ति, अवेद्यत्वमस्ति, वेद्यत्वं नास्ति, भग्नावरणचैतन्यं नास्ति। किमर्थं भग्नावरणचैतन्यं नास्ति? आवरणमेव नास्ति, आवरणमेव नास्ति इति कृत्वा भग्नावरणचैतन्यरूपं फलं तत्र नास्ति। तस्मात् फलव्याप्यत्वं नास्ति, तस्मात् फलव्याप्यत्वरूपं वेद्यत्वं नास्ति, तस्मात् अवेद्यत्वमस्ति। अवेद्यत्वमस्ति शुक्तिरूप्यादौ सुखदुःखादौ च। द्वितीयं दलमस्ति वा? तदप्यस्ति, अपरोक्षव्यवहारयोग्यत्वमस्ति। एवञ्च स्वप्रकाशत्वलक्षणमेव तत्र आगतम्, अस्वप्रकाशत्वं न आगतं। तस्मात् किं सुखादौ भागासिद्धिः, शुक्तिरूप्यादौ साधनवैकल्यञ्च इति पूर्वपक्षिणा उक्तं। शुक्तिरूप्यं दृष्टान्तः, तत्र साधनं हेतुः नास्ति, यतः स्वप्रकाशत्वमेव तत्र अस्ति, अस्वप्रकाशत्वं नास्ति इति स्थितिः। पक्षीभूते सुखदुःखादौ अपि अयं हेतुर्नास्ति इति कृत्वा भागासिद्धिः इत्येवं दोषद्वयम् उक्तम्। तत्र उच्यते कश्चन परिष्कारः इतोपि अपेक्षते इत्येव। अपरोक्षव्यवहारयोग्यत्वं
नास्ति इत्युक्त्वा वारणीयम्। अपरोक्षव्यवहारयोग्यत्वम् इत्यस्य पूर्वपक्षिणः कः अर्थो गृहीतः? अपरोक्षः इत्याकारकव्यवहारयोग्यत्वम् इति। तर्हि शुक्तिरूप्यादवपि शुक्तिरूप्यम् अपरोक्षम् इत्याकारकव्यवहारविषयत्वयोग्यत्वमस्ति। सुखदुःखादावपि सुखदुःखादिकम् अपरोक्षम् इत्याकारकव्यवहारविषयत्वयोग्यत्वमस्ति। तस्मात् भवदुक्तरीत्या स्वप्रकाशत्वलक्षणस्य तत्र अतिव्याप्तिः स्यादेव, तथा च अस्वप्रकाशत्वं न स्यादेव। तस्मात् किं कर्तव्यम्? अपरोक्षव्यवहारयोग्यत्वम् इत्यस्य परिष्कारः कर्तव्यः। अविद्यानिवर्तकवृत्तिविषयत्वम् अज्ञाननिवर्तकवृत्तिविषयत्वयोग्यत्वम् इति योजनीयम्। अज्ञाननिवर्तकवृत्तिविषयत्वयोग्यत्वं किम्? अपरोक्षव्यवहारयोग्यत्वम् इत्यस्य तात्पर्यार्थः अज्ञाननिवर्तकवृत्तिविषयत्वयोग्यत्वम् इति वक्तव्यम्। अज्ञाननिवर्तिका या वृत्तिः इत्युक्ते प्रमाणजन्या वृत्तिरेव भवति। प्रमाणजन्या या वृत्तिः सा एव अज्ञाननिवर्तिका। तर्हि शुक्तिरूप्यादौ यद्यपि अपरोक्षम् इति व्यवहारः अस्ति, परन्तु इदानीं परिष्कृतरीत्या पश्यामश्चेत् अज्ञाननिवर्तकवृत्तिविषयत्वयोग्यत्वं तत्र अस्ति वा? नास्ति। यतोहि शुक्तिरूप्यं प्रमाणग्राह्यं न, सुखदुःखादिकमपि प्रमाणग्राह्यं न मनसः अनिन्द्रियत्वस्य साधितत्वात्। तथा च सुखदुःखादौ शुक्तिरूप्ये च प्रमाणजन्यवृत्तिविषयत्वयोग्यत्वं नास्ति। तत्र या वृत्तिः शुक्तिरूप्ये का वृत्तिरस्ति? अविद्यावृत्तिरस्ति। सा वृत्तिः अविद्यानिवर्तकवृत्तिर्नास्ति, स्वयमेव सा अविद्यावृत्तिः। अविद्यानिवर्तकवृत्तिर्नाम अन्तःकरणवृत्तिर्भवेत्। सुखस्थले अन्तःकरणवृत्तिरस्ति इति कश्चन पक्षः, नास्ति इति कश्चन पक्षः। अस्ति इति पक्षेपि सा अज्ञाननिवर्तिका वृत्तिर्नास्ति, यतः सुखस्थले अज्ञानमेव नास्ति, प्रमाणजन्यापि नास्ति सा वृत्तिः। यदि वृत्तिरेव नास्ति तर्हि चिन्ता एव नास्ति अज्ञाननिवर्तकवृत्तिविषयत्वं, परन्तु वृत्तिं स्वीकृत्यैव इदं योजनीयम्। यतोहि अज्ञाननिवर्तकवृत्तिविषयत्वम् इति लिखितं खलु, तर्हि सुखस्थलेपि काचन वृत्तिरस्ति इति पक्षमादाय एव इदं योजनीयम् इत्यपि ज्ञातव्यं। तदेव उक्तं। तथा च शुक्तिरूप्यादौ स्वप्रकाशत्वस्य लक्षणस्य अतिव्याप्तिर्नास्ति, तस्माद् अस्वप्रकाशत्वरूपं दृश्यत्वं तत्र लभ्यते समन्वयति इत्याशयः अस्ति। तदुच्यते, न च फलव्याप्यत्वाभावविशिष्टं यद् अपरोक्षव्यवहारयोग्यत्वं तस्य ब्रह्मणि इव अविद्या अन्तःकरणादौ शुक्तिरूप्यादौ च सत्त्वेन असिद्धिसाधनवैकल्ये इति वाच्यम् इति अस्य व्याख्यानं कृतमेव। फलव्याप्यत्वं वेद्यत्वम्, अवेद्यत्वं नाम फलव्याप्यत्वाभावः। अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वं नाम फलव्याप्यत्वाभावविशिष्टम् अपरोक्षव्यवहारयोग्यत्वम् इत्यर्थः। इदञ्च ब्रह्मणि अस्ति, ब्रह्मणि अस्तु, चिन्ता नास्ति, परन्तु अविद्या न ब्रह्मणि अस्ति इति न, ब्रह्मणि नास्ति, ब्रह्मणि नास्ति इति सम्यगेव। मिथ्यात्वाभाववति ब्रह्मणि न अन्यथा जातं। ब्रह्मणि स्वप्रकाशत्वस्य स्वरूपं खलु, तर्हि ब्रह्मणि अस्ति इति वक्तव्यं। ब्रह्मणि अस्ति सम्यगेव, समन्वयः अपेक्षते, परन्तु शुक्तिरूप्यादौ पक्षीकृते सुखदुःखादौ च स्वप्रकाशभिन्नत्वं खलु वक्तव्यं, तन्न आयाति, स्वप्रकाशत्वमेव आयाति इति दोषः। तदेव उक्तं, ब्रह्मणि इव अविद्या अन्तःकरणादौ, अविद्यायाम् एवम् एव अन्तःकरणे, अन्तःकरणम् अस्माकं रीत्या अपरोक्षव्यवहारयोग्यम्, अन्तःकरणत्वेन रूपेण नास्ति, परन्तु किञ्चित् अन्येन रूपेण, अहम् इति रूपेण अन्तःकरणम् अपरोक्षव्यवहारयोग्यं। सुखी सुखित्वेन दुःखित्वेन एतादृशैः अनेकैः रूपैः अन्तःकरणं प्रत्यक्षमस्ति। अन्तःकरणं मनः प्रत्यक्षं न इति अस्माभिर्नोच्यते, परन्तु प्रत्यक्षं न इत्यपि वक्तुं शक्यते। केन रूपेण? मनस्त्वेन रूपेण, अन्तःकरणत्वेन रूपेण तत्र प्रत्यक्षं न, सुखित्वेन रूपेण प्रत्यक्षम्, अहंत्वेन रूपेण प्रत्यक्षम् इति वक्तव्यम्। एवञ्च अपरोक्षव्यवहारयोग्यत्वं तत्र अस्ति। अपरोक्षव्यवहारयोग्यत्वम् अपेक्षते इति कृत्वैव तस्य अणुत्वं वारितम्। यदि अणु स्यात् तर्हि अपरोक्षयोग्यत्वं न स्यात् इति, तस्मात् अणुत्वं त्यक्तम्, अपरोक्षव्यवहारयोग्यमेव तत्। परन्तु अवेद्यं,
अवेद्यं नाम किं फलाव्याप्यं फलाव्याप्यत्वमस्ति इति कृत्वा शुक्तिरूप्यादौ च सत्वेन असिद्धि साधनवैकल्ये इत्युक्ते स्वप्रकाशत्वं तत्र अस्ति इति कृत्वा अस्वप्रकाशत्वं नास्ति इति आयातम् इति वाच्यं तत्र निराकरणं करोति अज्ञाननिवर्तकवृत्तिविषयत्वयोग्यत्वस्य अपरोक्षव्यवहारयोग्यपयोग्यत्वपदेन विवक्षितत्वात् इति समन्वयः पूर्वमेव कृतः तस्य च अविद्यादौ शुक्तिरूप्यादौ च असत्वात् न असिद्धिसाधनवैकल्ये स्वप्रकाशत्वस्य स्वरूपं तत्र नास्ति तस्मात् स्वप्रकाशभिन्नत्वरूपो हेतुः तत्र आयाति यथा च घटादेः फलव्याप्यत्वं तथा अग्रे वक्ष्यामः घटे फलव्याप्यत्वमस्ति वा इति कश्चित् मध्ये पृच्छति तदवश्यमस्ति अग्रे अग्रे इत्युक्ते प्रतिकर्मव्यवस्थाप्रकरणम् आगच्छति तत्र तत्सर्वं निरूपयिष्यामः फलव्याप्यत्वं कुत्र अस्ति वृत्तिव्याप्यत्वं कुत्र अस्ति इत्यादिकं सर्वं तत्र स्पष्टं निरूपितमस्ति इतः परम् अविद्यानिवृत्तेः पञ्चमप्रकारत्वाभ्युपगमपक्षे तत्र व्यभिचारवारणाय अज्ञानकालीन अज्ञानकालवृत्तित्वं हेतुविशेषणं देयम् अविद्यानिवृत्तेः पञ्चमप्रकारत्वाभ्युपगमपक्षे इदं ज्ञायते वा अविद्यानिवृत्तिः पञ्चमप्रकारः इति कश्चन पक्षः अस्ति सिद्धान्तलेशसङ्ग्रहेऽपि सः पक्षः चतुर्थे परिच्छेदे निरूपितः प्रकारचतुष्टयोत्तीर्णा पञ्चमप्रकारा अविद्यानिवृत्तिः इति यतोहि तत्र एवं चिन्तितम् अविद्यानिवृत्तिः इति कश्चन पदार्थः अविद्यानिवृत्तिः अविद्याध्वंसः इति चिन्तयतु अविद्यानिवृत्तिः अविद्यानिवृत्तिः सती वा असती वा सदसती वा सदसद्विलक्षणा वा इति प्रश्नः अविद्यानिवृत्तिः न सति यतोहि अविद्यानिवृत्तिः यदि सती स्यात् तर्हि ब्रह्मापेक्षया अन्यत् किञ्चित् सत्पदार्थः आगतः इति कृत्वा द्वैतापत्तिः तर्हि अविद्यानिवृत्तिः असति इति वक्तव्यम् यदि अविद्यानिवृत्तिः असती स्यात् तर्हि ज्ञानजन्या न स्यात् ज्ञानेन अविद्यानिवृत्तिर्जायते इति वक्तव्यम् असतस्तु उत्पत्तिर्नास्ति तस्मात् अविद्यानिवृत्तिः न असति नापि सदसति विरोधात् सत्त्वम् असत्त्वम् एतद्द्वयम् अस्तु इत्यपि वक्तुं न शक्यते तर्हि किं कर्तव्यम् अविद्यानिवृत्तिः सदसद्विलक्षणा इति वक्तव्यं तत् सम्यगेव खलु तदपि न इत्युक्ते तदपि न इति बहुभिः आचार्यैः प्रायेण सर्वैरपि अविद्यानिवृत्तिः सदसद्विलक्षणा इत्येव स्वीकृतं परन्तु केषाञ्चित् आचार्याणां तत्र सन्तोषो नास्ति किमर्थम् इत्युक्ते अविद्यानिवृत्तिः यदि सदसद्विलक्षणा स्यात् कश्चन नियमः अस्ति वेदान्ते शास्त्रे यत् जन्यं सदसद्विलक्षणं तत्सर्वम् अविद्योपादानकम् इति नियमः यत् जन्यं सदसद्विलक्षणं तत्सर्वम् अविद्योपादानकम् इति नियमः अविद्यायाः अविद्योपादानकत्वं वारयितुं जन्यम् इत्युक्तं यतोहि अविद्यापि सदसद्विलक्षणा अविद्यायाः अपि अविद्यान्तरम् उपादानम् इति कल्प्यते चेत् अनवस्था भविष्यति अतः अविद्यां विहाय अन्यत् सर्वम् अविद्याजन्यम् इति स्वीकारे अविद्याजन्येषु सर्वत्र तत्रैव उपादानापेक्षा तर्हि अविद्यानिवृत्तेरपि जन्यत्वं वक्तव्यं सदसद्विलक्षणत्वञ्च स्वीकृतम् अविद्यानिवृत्तिः ज्ञानेन जायते ज्ञानेन अविद्यानिवर्तते इत्यस्य कोऽर्थः ज्ञानेन अविद्यानिवृत्तिर्जायते इत्यर्थः एवञ्च जायमाना इयम् अविद्यानिवृत्तिः यदि सदसद्विलक्षणा इत्यपि स्वीक्रियते तर्हि तस्याः अविद्या उपादानम् इति वक्तव्यम् अस्तु उच्यतां कः क्लेशः इत्युक्ते उपादेयेन सह सर्वदा उपादानमपि अनुवर्तते इत्यपि वक्तव्यम् उपादानं विना उपादेयम् अनुवर्तते इति वक्तुं न शक्यते अस्तु उपादानम् अविद्यापि अनुवर्तते इति उच्यतां कः क्लेशः इत्युक्ते मोक्षेपि अविद्या अनुवर्तते इत्यापतति यतोहि अविद्यानिवृत्तिः मोक्षकाले अस्ति मोक्षकाले अविद्यानिवृत्तिरस्ति तस्माद् अविद्यानिवृत्तेः उपादानभूता अविद्यापि मोक्षे अस्ति इति वक्तव्यमापतति एतद्भयात् कैश्चिदाचार्यैः किं कृतम् अविद्यावृत्तिनिवृत्तिः पञ्चमप्रकारा इति सदपि न सति अपि न असति अपि न सदसति अपि न सदसद्विलक्षणा अपि न अपि तु इतोपि कश्चन पञ्चमः प्रकारः अन्वेष्टव्यः तत्र तस्यां गोष्ठ्याम् इयं स्थापनीया इयमेका एव
तत्र एकाकिनी इयम् अविद्यानिवृत्तिः तत्र तिष्ठति, अन्यः कोऽपि तत्र नास्ति पञ्चमप्रकारपक्षे। अयमेव अविद्यानिवृत्तेः पञ्चमप्रकारत्वपक्षः। अस्तु, इदं प्रकृते किमर्थम् उक्तम् इत्युक्ते, अविद्यानिवृत्तेः पञ्चमप्रकारत्वाभ्युपगमपक्षे तत्र व्यभिचारः। कथं व्यभिचारः? अविद्यानिवृत्तेः पञ्चमप्रकारत्वपक्षे तत्र मिथ्यात्वं न वक्तव्यम्। मिथ्यात्वाभाववत्याम् अविद्यानिवृत्तौ स्वप्रकाशत्वमस्ति वा? स्वप्रकाशत्वं न स्वीक्रियते, मिथ्यात्वमपि न स्वीक्रियते, अत एव पञ्चमप्रकार इत्युक्तम्। अविद्यानिवृत्तिः न मिथ्या, किन्तु यतः अविद्योपादानकं नास्ति अतः मिथ्या न, अत एव विलक्षणप्रकारः। एतत् सर्वम् अनपेक्षितमेव, कैश्चित् तथा उक्तं, तत् इदानीं विचारे आनन्दं जनयति इति कृत्वा तत् स्वीकृत्य सर्वत्र आलोचनं क्रियते तावदेव। तस्य कापि अपेक्षा वस्तुगत्या वेदान्तशास्त्रे नास्ति, परन्तु कैश्चिदेवं नूतनं किञ्चित् कल्पनं कृतं खलु, तदादाय किञ्चित् शङ्काम् उत्थापयति, उत्तरञ्च वदामः तावदेव। अविद्यानिवृत्तेः पञ्चमप्रकारत्वपक्षे अस्वप्रकाशत्वम् अस्ति, मिथ्यात्वं च नास्ति। एवञ्च मिथ्यात्वरूपसाध्याभाववत्याम् अविद्यानिवृत्तौ अस्वप्रकाशत्वरूपहेतोस्सत्त्वाद्व्यभिचारः। तद्वारणाय किं कर्तव्यम् इत्युक्ते, अज्ञानकालवृत्तित्वं हेतुविशेषणं देयं। स्पष्टम्, अविद्यानिवृत्तिः अविद्याकाले तु न भवति, अज्ञानकालवृत्तिः न भवति इयम् अविद्यानिवृत्तिः। अज्ञानं निवृत्तं चेदेव खलु अविद्यानिवृत्तिस्तिष्ठति। एवञ्च अविद्यानिवृत्तिकाले अज्ञानकालवृत्तित्वम् अविद्यानिवृत्तौ नास्ति। एवञ्च अज्ञानकालवृत्तित्वे सति अस्वप्रकाशत्वं दृश्यत्वम् इति एवं रीत्या योजनीयं। वस्तुगत्या एतदर्थमेव योजनीयम् इत्येव न, असति व्यभिचारवारणायापि योजनीयमेव, यतोहि असति अस्वप्रकाशत्वम् अस्ति, मिथ्यात्वाभाववति शशशृङ्गादौ अस्वप्रकाशत्वम् अस्ति इति कृत्वा तत्रापि व्यभिचारः स्यादेव, तदर्थं किमपि न कृतम् एतावता। अनेन दलेन तदपि वारयितुं शक्यते, यतः अज्ञानकालवृत्तित्वं नास्ति खलु, कालवृत्तित्वमेव नास्ति तस्य। वस्तुगत्या तत्रैव यदि व्यभिचारो वारणीयः तर्हि कालवृत्तित्वं पर्याप्तं, कालसम्बन्धित्वम् इति पर्याप्तम्। अज्ञानकालवृत्तित्वम् इति तु नापेक्षते अधिकम्। अज्ञानकालवृत्तित्वपर्यन्तं निवेशनं किमर्थम् इत्युक्ते, पञ्चमप्रकारविद्यानिवृत्तौ व्यभिचारवारणायैव इत्यपि ज्ञातव्यम्। तदेव उक्तं, तेनैव तुच्छेऽपि न व्यभिचारः इति, एतद्दलनिवेशेनैव निवेशनेनैव तुच्छेऽपि व्यभिचारो वारयितुं शक्यते। एवमेव सर्वेषु हेतुषु व्यभिचारपरिहाराय यतनीयं मार्गः अस्माभिः प्रदर्शितः, अन्यत्रापि एवं चोद्यानि आगतानि चेत् युष्माभिरेव व्युत्पत्त्या योजनीयं यतनीयं। सद्विविक्तत्वमात्रे तु तुच्छे, सद्विविक्तत्वमात्रे साध्ये तु साध्ये तुच्छे पञ्चमप्रकाराविद्यानिवृत्तौ च न व्यभिचारगन्धोऽपि इति तत्र इति सर्वम् अवदातम् इति। तत्र मिथ्यात्वं, मिथ्यात्वस्य पञ्चस्वरूपाणि निर्दिष्टानि, सद्विविक्तत्वं मिथ्यात्वम् इति पञ्चमकल्पः अस्ति। सद्विविक्तत्वरूपं मिथ्यात्वं यदि साध्यते, तस्य साध्यत्वे तुच्छे पञ्चमप्रकाराविद्यानिवृत्तौ च व्यभिचारगन्धोऽपि नास्ति, यतोहि पञ्चमप्रकार अविद्यानिवृत्तौ सद्विविक्तत्वं नास्ति वा? सद्विविक्तत्वम् इत्यस्य यत् परिष्कृतं रूपं चिन्तितं तन्नास्ति इति, सद्विविक्तत्वं नास्ति अतः तत्र व्यभिचारगन्धोऽपि नास्ति इति सर्वम् अवदातम् इति अभिप्रायेण इदम् इदानीं समापितम्। अत्र किञ्चित् अधिकं निरूप्यते, किं निरूप्यते इत्युक्ते, दृश्यत्वम् इत्यस्य एतावन्ति परिष्कृतानि रूपाणि उक्तानि। एतावता दृश्यत्वस्य स्वरूपम् उक्त्वा पक्षीकृतेषु सर्वेषु पदार्थेषु अस्ति, दृष्टान्तेऽप्यस्ति, मिथ्यात्वाभाववति कुत्रापि नास्ति, एतत् सर्वम् उक्तम्। एतावता व्यभिचारो न प्रष्टुं शक्यते, सर्वमस्ति, तथापि व्याप्ति कथं गृहीता इति भवति खलु, यत्र यत्र दृश्यत्वं तत्र मिथ्यात्वम् इति व्याप्तिर्ग्राह्या
केवलं भूयो दर्शनेनैव व्याप्तिर्गृह्यते वा। अस्तु व्याप्ति कथं गृहीता इत्युक्ते दृष्टान्तीकृते सर्वत्र दृश्यत्वमस्ति शुक्तिरूप्यादौ दृश्यत्वमस्ति मिथ्यात्वञ्च वर्तते व्याप्तिर्गृह्यते। घटादौ न गृह्यते खलु इत्युक्ते किमर्थं ग्राह्यं तत्सर्वं पक्षीकृतमस्ति। एवञ्च यत्र मिथ्यात्वं न सिद्धं तत्सर्वं पक्षीकृतं, यत्र मिथ्यात्वं सिद्धं तत्र अस्ति एव हेतुः इति एतावता सर्वं सुस्थम् इति न मन्तव्यम्। अप्रयोजकत्वशङ्कायां कृतायां तत्र हेतोः अस्य हेतोः साध्य साधकत्वं कथम् इति वक्तव्यं, दृश्यत्वम् अस्ति इति कृत्वा मिथ्यात्वं वक्तव्यम् इत्यस्य कोऽर्थः। यः कश्चन धर्मः भवता हेतुत्वेन उच्यते तत् दृष्टान्ते अस्ति, एवं न तावन्मात्रेण साध्यं साधयति इति न, हेतोः साध्यप्रयोजकत्वं कथम् इति अपेक्षते। दृश्यत्वमस्ति, मिथ्यात्वं मास्तु, हेतुरस्तु साध्यं मास्तु इति पृष्टे दृष्टान्ते सर्वत्र अस्ति तावन्मात्रेण न अलम्। यदि मिथ्यात्वं न स्यात् तर्हि दृश्यत्वं न स्यात्, कुतः इति वक्तव्यं। मिथ्या न भवति चेत् न दृश्यते वा इति खलु आयाति। यत् मिथ्या न भवति तत् न दृश्यते इत्येव उक्तं भवति। दृश्यते खलु अयं प्रपञ्चः, तर्हि मिथ्यैव इति कोऽभिप्रायः इति सर्वे आश्चर्यम् अनुभवन्ति। दृश्यते चेत् मिथ्या वा इत्युक्ते शुक्तिरूप्यादिकमपि दृश्यते मिथ्या भवति इत्युक्ते दृश्यते इत्येतावन्मात्रेण मिथ्या भवति इति कथं कल्पनं क्रियते, तस्य आशयः कः इति वक्तव्यं। तत्र एवम् उच्यते, स एव आशयः, दृश्यते चेत् मिथ्या भवति इत्येव। यदि मिथ्या न स्यात् तर्हि नैव दृश्यते, नैव द्रष्टुं शक्यते, नैव ज्ञातुं शक्यते। कथम् इत्युक्ते यः ज्ञानस्य विषयो भवति स एव खलु ज्ञातुं शक्यते। ज्ञानस्य कः विषयो भवति इति आलोचनीयं, तत् कथम् आलोचनीयम् इत्युक्ते ज्ञानस्य विषयस्य च कः सम्बन्धः इति पर्यालोचनीयम्। ज्ञानस्य च विषयस्य च कः सम्बन्धः इत्येतत् पर्यालोचनाय एकं प्रकरणम् अग्रे वर्तते। तस्मिन् प्रकरणे वस्तुगत्या तत् प्रकरणं पठ्यते चेदेव युष्माभिः इदम् अवगन्तुं शक्यते, दृश्यत्वहेतुः कथं साध्यसाधकः इति। एवञ्च केवलम् एतत् प्रकरणं पठित्वा हेतोः स्वरूपम् इदानीं किमस्ति, अस्माभिः एतावता विचारेण किं कृतमस्ति, साध्यत्वेन निवेशनीयं योग्यं स्वरूपं किम् इति उक्तं तावदेव। हेतुत्वेन निवेशयितुं योग्यं स्वरूपं किं, तत्र साङ्केतिकदोषाः परिहृताः। साङ्केतिकदोषः इत्युच्यते खलु टेक्निकल् मिस्टेक्, तत्सर्वं परिहृतं तावदेव। तस्य स्वारस्यं न ज्ञायते एतावतापि, केन कारणेन अयं हेतुः साध्यं साधयति इति सर्वं ज्ञातव्यं चेत् अग्रे प्रकरणानि पठनीयान्येव वर्तन्ते। अग्रे च दृग्दृश्यसम्बन्धानुपपत्तिः इत्येकं प्रकरणं। दृग्दृश्ययोः लोकप्रसिद्धाः सम्बन्धाः केऽपि निरूपयितुं न शक्यन्ते इति तत्र महता यत्नेन निरूपणं कृतमस्ति। ज्ञानस्य विषयस्य च कः सम्बन्धः इति विचारः, किं नैयायिकानां सम्प्रदाये अनेके प्रसिद्धसम्बन्धाः वर्तन्ते, साक्षात् सम्बन्धाः परम्परासम्बन्धास्य सर्वे परीक्षिताः, संयोगो वा समवायो वा स्वरूपसम्बन्धो वा कालिकसम्बन्धो वा, एवं रीत्या परम्परासम्बन्धाः अनेके, सर्वत्र अनेक आत्माश्रयः अन्योन्याश्रयः इत्येवं दोषाः उक्ताः। यः कोऽपि सम्बन्धः भवता आनीयतां, साक्षात् सम्बन्धो वा परम्परासम्बन्धो वा, सर्वोपि सम्बन्धः न घटते, न निरूपयितुं शक्यते इत्युच्यते। अन्ततो गत्वा परम्परासम्बन्धो नैव वक्तव्यः, परम्परासम्बन्धं ज्ञानविषययोः परम्परासम्बन्धं वक्तुं केनापि यत्नो न कर्तव्यः, तत् प्रतीतिविरुद्धम्। उच्यते चेत् साक्षात् सम्बन्धो वक्तव्यः। कः साक्षात् सम्बन्धः? विषयत्वं, विषयविषयीभावः इत्युच्यतां, कः क्लेशः इति नैयायिकः वदेत्। ज्ञानस्य विषयस्य च कः सम्बन्धः? ज्ञानस्य विषये विषयत्वं सम्बन्धः, विषयस्य ज्ञाने विषयित्वं सम्बन्धः। किमत्र नूतनं पराक्रमस्य विषयः कः वर्तते इति चेत् तथा न। किं नाम विषयत्वम् इति वक्तव्यं? विषयत्वम् इत्यस्य कोऽर्थः? तदेव निरूप्यताम् इति पृच्छति अद्वैती। किं पृच्छति? विषयत्वं नाम किम् इति वक्तव्यम्। विषयत्वं नाम इदं वा तद्वा एतद्वा इति बहु परीक्ष्य किमपि न वक्तुं शक्यते। अन्ततो गत्वा स्वरूपसम्बन्धविशेषः इति वक्तव्यम्। किमर्थम् एवं वक्तव्यं? तस्य विषयत्वस्य किञ्चित् सखण्डं स्वरूपं लक्षणं, विषयत्वस्य लक्षणं
वक्तव्यं तन्नैव वक्तुं शक्यते यत्किमपि उच्यते चेत् अतिप्रसक्तिः अव्याप्तिः अतिव्याप्तिः सर्वोऽपि दोषः भवति इत्युक्त्वा पराजितेन नैयायिकेन अन्ततो गत्वा किं वक्तव्यं नैयायिको वा यः कोऽपि वा प्रतिपक्षे वर्तते तेन किं वक्तव्यं स्वरूपसम्बन्धविशेषः इति स्वरूपसम्बन्धविशेषः इति कथनेन सर्वं सामञ्जस्यं वा न निर्वक्तुं यत्र यत्र न शक्यते तत्रैव स्वरूपसम्बन्धविशेषः इति कथनं यस्य निर्वचनं मुखेन वक्तुं न शक्यते मुखमुद्घाट्य वक्तुं न शक्यते तत्र स्वरूपसम्बन्धः इति तादृशं किमपि अपेक्षते लोके तत् किम् इति वक्तुं न शक्यते तर्हि स्वरूपसम्बन्धविशेषः इत्युक्त्वा पलायनं न कर्तव्यं क्रियतां चिन्ता नास्ति परन्तु अनिर्वचनीयतावादपादसेवा गतिस्तयोः इत्युच्यते अनिर्वचनीयतावादिनामेव मतं शिरसा वहामि इत्यर्थः निर्वक्तुं न शक्यते परन्तु अनुभवे तादृशं किमपि प्रतीयते अस्तु प्रतीयतां प्रतीयते इत्येतावन्मात्रेण अहं स्वीकरोमि इति यः वदति सः कोऽर्थः तस्य निर्वचनं कर्तुं न शक्यते तस्य परन्तु अनुभवम् अनुभवो वर्तते खलु तस्मात् तत् स्वीकरोमि इति अत एव उच्यते मिथ्या इति मयापि प्रपञ्चः अनुभवे नास्ति इत्युच्यते वा प्रपञ्चः नानुभूयते इत्युच्यते वा अनुभूयते अतः अनुभूयमानस्य का व्यवस्था इति क्रियते अस्माभिः विचार्यते सिद्धान्तिनां रीत्या किं भवति इत्युक्ते विषयत्वं नाम दृक् पदार्थस्य दृश्यस्य च सम्बन्धः सम्बन्धं विना दृक्पदार्थेन दृश्यं प्रकाशयितुं न शक्यते दृक् स्वप्रकाशपदार्थः स्वप्रकाशेन दृक्पदार्थेन सह सम्बन्धो यस्य नास्ति यस्य दृश्यस्य नास्ति तस्य दृश्यत्वं न भवति तत् ज्ञातुं न शक्यते किं तर्हि अस्माभिः ज्ञायते दृक्पदार्थेन सम्बन्धः पदार्थः ज्ञायते तर्हि दृक्पदार्थस्य दृश्येन सह कः सम्बन्धः इति वक्तव्यं किं संयोगो वा समवायो वा इति चिन्त्यतां सिद्धान्तरीत्या विचारः यदि आरभ्यते तर्हि दृक्पदार्थो नाम कः ब्रह्मैव ब्रह्मणः प्रपञ्चेन सह कस्सम्बन्धः इति पृष्टे अन्ततो गत्वा एकः सम्बन्धः क्लुप्तः वर्तते कारणत्वप्रयुक्तं तादात्म्यम् अभिन्नजग अभिन्ननिमित्तोपादानकारणम् इति वर्तते खलु श्रुतौ ब्रह्म प्रपञ्चस्य कीदृशं कारणं निमित्तो निमित्तकारणम् उपादानकारणञ्च इत्युच्यते उपादानकारणस्य उपादेयस्य च कस्सम्बन्धः तादात्म्यम् तर्हि ब्रह्मणः प्रपञ्चस्य च तादात्म्यं वक्तव्यं वास्तविकं तादात्म्यं वक्तुं शक्यते वा न शक्यते जडस्य चेतनस्य च वास्तविकं तादात्म्यं न वक्तुं शक्यते अपि च वास्तविकं तादात्म्यं न वक्तव्यम् इत्यपि श्रुतिरेव वदति नेह नानास्ति किञ्चन इति जगतः निषेधं कुर्वति श्रुतिः इदं यत् तादात्म्यं तत् वास्तविकं न वाचारम्भणं विकारो नामधेयम् इत्येवम् उक्त्वा श्रुतिः प्रपञ्चस्य निषेधं च कुर्वती श्रुतिः किं ग्राहयति उच्यते चेत् कस्सम्बन्धो वक्तव्यः तादात्म्यमेव वक्तव्यं तच्च तादात्म्यं वास्तवं न वक्तव्यं तदेव अस्माकम् अपेक्षते आरोपितं तादात्म्यम् इति स्वीकुर्मः एवञ्च संयोगः इत्यादिकं न अन्वेषणीयं संयोगः इत्युच्यमाने संयोगसम्बन्धस्य यत् स्वरूपं परे निरूपयन्ति तेषां मार्गम् अनुसृत्य वक्तव्यं स्यात् ते किं वदेयुः द्रव्ययोरेव संयोगः इत्यादिकं वदेयुः तर्हि अस्य द्रव्यत्वं निरूपणीयम् इत्यादिकं महान् श्रमः अपि च जगदन्तर्गतेषु गुणेषु संयोगो न स्यात् महान् क्लेशः भवति तत्सर्वं पर्यालोचना तत्सर्व परिशोधनापेक्षया स्वसिद्धान्तरीत्या क्लुप्तं यत् तादात्म्यं तदेव आरोपितं तादात्म्यम् इति स्वीकृत्य वक्तव्यम् एतावता निरूपणेन किमायातं दृग्रूपे ब्रह्मणि स्वप्रकाशे ब्रह्मणि यत् तादात्म्येन अध्यस्तं वस्तु तदेव दृश्यते अन्यत् नैव दृश्यते अनेन अभिप्रायेणैव खलु सत्तादात्म्यं निवेश्यते सत्तादात्म्यं यत्र अस्ति तदेव सत्त्वेन प्रतीयते चित्तादात्म्यं यत्र अस्ति तदेव प्रतीयते ज्ञातव्यं चित्तादात्म्यमस्ति इत्यस्य कोऽर्थः प्रतीयते चित् नाम किं ज्ञानं ज्ञानात्मकं वस्तु इदं स्वप्रकाशं ब्रह्म ज्ञानात्मकं वस्तु ज्ञानात्मकेन वस्तुना यत् तादात्म्यं लभते तत् ज्ञायते सद्रूपेण वस्तुना सम्बद्धं सद्रूपेण भासते अत्र विद्यमानं सत्त्वं तत्रापि भासते अत्र विद्यमानं स्फुरणं तत्रापि भासते तस्मात् घटस्फुरति
कुतः स्फुरणे अध्यस्तत्वात्। घटः सत्त्वेन स्फुरति कुतः सद्रूपे ब्रह्मणि अध्यस्तत्वात्। घटः इष्टत्वेन प्रतीयते कुतः आनन्दात्मके अध्यस्तत्वात्। एवम् अस्माकं प्रक्रिया, इमां प्रक्रियाम् आश्रित्येव इदं निरूपणीयम् इति। वस्तुगत्या पश्यन्तु, बौद्धोऽपि इत्थमेव निरूपयति। बौद्धस्तु विज्ञानवादी बौद्धः किं कृतवान्, ज्ञानात् बहिः प्रपञ्चो नास्ति इत्युक्तवान्। क्षणिकविज्ञान विज्ञानस्वरूप एव घटादिः इत्युक्तवान्। किमर्थं तथा वदति इत्युक्ते, यदि घटः विज्ञानस्वरूपो न स्यात् तर्हि घटस्य प्रकाशो न स्यात्। भामत्यां संविदः स्वप्रकाशत्वनिरूपणात्मकः कश्चन भागः अस्ति। तस्य पर्यवसानं कथम् इत्युक्ते, बौद्धाः आगत्य पृच्छन्ति, ज्ञानात्मकत्वं वक्तव्यम्, अन्यथा तत्र कश्चित् पदार्थः संवित् स्वप्रकाश इति कृत्वा जडस्य किमायातं, स्वभावजडयोः अर्थात्मनोः किमायातं, किमपि नायातं। संवित् स्वप्रकाशात् तेन किं, संवित् भिन्नस्य घटस्य किमायातम् इति पृष्ट्वा पृष्ट्वा कुत्र नीतं, बौद्धः आनीतः। बौद्धः आगत्य उक्तवान्, संविदेव घटः इति वक्तव्यमिति। संवित् नाम ज्ञानं, ज्ञानमेव घटः, ज्ञानापेक्षया अन्यो घट एव नास्ति इति। एवं वा, तर्हि स्वप्रकाशः घटस्य ज्ञानात्मकत्वात् घटस्यापि प्रकाशः प्रतीतिः निरूपयितुं शक्यते इति सम्यक्। परन्तु अनुभवविरोधः, ज्ञानं अन्तः अनुभूयमानं किञ्चित्, घटस्तु बहिरनुभूयमानः कश्चन पदार्थः, तयोः वास्तविकं तादात्म्यं कथं भवति इति, तत् कथञ्चित् कल्पनीयमिति तस्य वादः। अस्माभिः किमुच्यते, कथञ्चित् कल्प्यतां, कथञ्चित् कल्पनम् इत्यस्य कोऽर्थः, वास्तविकं तादात्म्यं नास्ति आरोपितं तादात्म्यमिति कल्प्यतामिति तावदेव। एवञ्च ज्ञानात्मके वस्तुनि आरोपिततादात्म्येन घटो वर्तते, आरोपिततादात्म्येन वर्तते, स च आरोपः बहिः कर्तव्यः, बहिरनुभूयते चेत् कृत्वा बहिः कल्पनीयः इति सर्वम् अद्वैतप्रक्रिया। तथा च एतावता इदं निरूपितं, ज्ञानात्मके वस्तुनि अध्यस्तत्वादेव विषयस्य प्रतीतिर्भवति। यः पदार्थः ज्ञानात्मके वस्तुनि न अध्यस्तः तस्य प्रतीतिरेव न भवति शशशृङ्गस्य। यथा ब्रह्म भिन्नं किञ्चित् प्रतीयते चेत्, दृश्यते चेत्, केन हेतुना, कुतो दृश्यते, दृग्रूपे ब्रह्मणि अध्यस्तत्वादेव दृश्यते, अन्यथा नैव दृश्यते। तर्हि दृश्यते इत्यस्य कोऽर्थः, दृशि अध्यस्तम् इत्यर्थः, तदेव उच्यते मिथ्या इति। एवञ्च मिथ्यात्वं विना दृश्यत्वं नैव उपपादयितुं शक्यते इत्येव आशयः। तस्मात् दृश्यत्वात् मिथ्या इति वक्तव्यम्। एवं रीत्या दृश्यत्वहेतुः निरूपितः। अत्र अग्रे जडत्वहेतुम् आरभामहे। इदानीं जडत्वमपि हेतुः, मया किमर्थं किञ्चित् प्रतीक्षा कृता इत्युक्ते, सद्विविक्तत्वमात्रे तु साध्ये इत्यस्ति खलु, तत्र अन्तिमपङ्क्तिः, तस्य इतोपि किञ्चित् विशिष्य विवरणम् अपेक्ष्यते। तद् वक्तव्यं चेत् अन्या काचन पूर्वपीठिका वक्तव्या, तत् ब्रह्मानन्दीयरीत्या कश्चन विशेषः तत्र अस्ति, तत् पश्चात् निरूपयिष्यामि। इदानीं तस्याः पङ्क्तेः अर्थः मया स्पष्टतया नोक्तः, एतावदेव उक्तं, सद्विविक्तत्वम् इत्यस्य यादृशपरिष्कारः अपेक्ष्यते तादृशपरिष्काराश्रयणे तत्र दोषो न भवति इत्यर्थः इति। तत् कथम् इति एतत् सर्वं किञ्चित् पृष्ठतो गत्वा निरूपणीयं, तदन्ते निरूपयिष्यामि। इदानीं जडत्वहेतुं पश्यामः। जडत्वमपि हेतुः इति सामान्यतः अस्य अर्थः ज्ञायते, जडत्वं ब्रह्म व्यतिरिक्ते अस्ति, असति नास्ति, असति ब्रह्मणि च जडत्वं नास्ति। असत् जडम् इत्युच्यते वा, नोच्यते, तस्मात् व्यभिचारो नास्ति। यथाश्रुतरीत्या पश्यामश्चेत् कोऽपि दोषो नास्ति। मिथ्यात्वं मिथ्यात्वाभाववति ब्रह्मणि जडत्वं नास्ति, असति च जडत्वं नास्ति, अन्यत्र सर्वत्र
पक्षीभूतेषु घटपटादिषु जडत्वमस्ति, अतः पक्षे हेतुरस्ति, दृष्टान्ते वर्तते। मिथ्याद्वा मिथ्यात्वाभावति विपक्षे कुत्रापि नास्ति, एवं जडत्वमपि हेतुः इति आयातम्। अत्र पूर्वपक्षी चोद्यमारभते, ननु किमिदं जडत्वं, किमिदं जडत्वम्? अज्ञातृत्वं वा, अज्ञानत्वं वा, अनात्मत्वं वा इति। त्रेधा विकल्पः, कथम्? अज्ञातृत्वं वा, अज्ञानत्वं वा, अनात्मत्वं वा, एते त्रयः विकल्पाः कथं सम्पादिताः इत्युक्ते, पश्यन्तु, जडम् इति व्यवहारः शास्त्रेषु कुत्र अस्ति, जडत्वव्यवहारः कुत्र अस्ति इति आलोचनीयम्। ज्ञानभिन्ने जडत्वव्यवहारः साङ्ख्यादीनां, ज्ञातृभिन्ने जडत्वव्यवहारः नैयायिकादीनां। नैयायिकस्तु किं मन्यते? आत्मा ज्ञानस्वरूपः इति न मन्यते, किन्तु ज्ञानवान् इति मन्यते, ज्ञाता इति मन्यते। आत्मा ज्ञानं न, किन्तु ज्ञाता। तर्हि नैयायिकस्य सविधे जडं नाम किम् इत्युक्ते, ज्ञातृभिन्नं जडम् इति सः वदिष्यति, ज्ञानवद्भिन्नं जडम्। ज्ञानभिन्नं जडम् इति न वदति, ज्ञानभिन्नं जडम् इति नैयायिको न वदति, यतोहि आत्मा ज्ञानभिन्न एव नैयायिकमते। तर्हि आत्मा जडः इति वदति वा? तथा न, घटादिकमेव जडं। केनाभिप्रायेण? ज्ञातृभिन्नम् इत्यभिप्रायेण। तस्मात् ज्ञातृभिन्नेषु जडत्वव्यवहारः अस्ति अयम्। तस्मात् ज्ञातृभिन्नत्वं जडत्वम्, अज्ञातृत्वं जडत्वम्, अज्ञातृत्वं नाम ज्ञातृभिन्नत्वम् इति, अज्ञानत्वम् इति इत्युक्ते ज्ञानभिन्नत्वं जडत्वं। साङ्ख्यमते आत्मा ज्ञानस्वरूपः, योगिमते च, साङ्ख्यानां योगिनां च मते आत्मा ज्ञानस्वरूपः। तर्हि किं नाम जडत्वं तेषां रीत्या? ज्ञानभिन्नं सर्वं जडं, ज्ञातृभिन्नम् इति नापेक्षते, किन्तु ज्ञानभिन्नं, ज्ञानभिन्नं सर्वं जडम्। अतः ज्ञानभिन्नत्वं जडत्वम्, अज्ञानत्वम्। अज्ञानत्वं नाम अज्ञाने विद्यमानो धर्मो धर्मः इति न, अज्ञानमिति कश्चन भावपदार्थः वेदान्तसिद्धान्ते अस्ति खलु, तत्र विद्यमानो धर्मः अज्ञानत्वम् इति न, किन्तु ज्ञानभिन्नत्वं जडत्वम् इत्यर्थः। अथवा अनात्मत्वम्, आत्मभिन्नत्वम् इति वा अस्तु, आत्मभिन्नं सर्वं जडम्। आत्मा ज्ञानस्वरूपो वा, ज्ञानवान् वा इत्यादिविशेषान् परित्यज्य लाघवेन आत्मभिन्नत्वं जडत्वम् इति त्रयधा विकल्पः। किं नाम जडत्वम् इत्यस्य? इदानीं पूर्वपक्षी क्रमेण खण्डयति, नाद्यः त्वन्मते पक्षे निक्षिप्तस्य एव अहमर्थस्य ज्ञातृत्वात् तत्र असिद्धेः इति। असिद्धिर्भवति, असिद्धिर्नाम कदा? पक्षे कुत्रचित् हेतुर्नास्ति चेत् असिद्धिः, असिद्धिर्नाम भागासिद्धिः, पक्षैकदेशे अयं हेतुर्न स्यादिति। पश्यन्तु, सिद्धान्तरीत्या अहमर्थः, अहमर्थः पक्षे प्रविष्टः। अहमर्थः इत्यस्य कोऽर्थः? अहम् इति प्रतीयमानः विशिष्टः आत्मा, अन्तःकरणविशिष्टः आत्मा, अहम् इत्यनुभूयमानः अन्तःकरण अध्यासविशिष्टः यः आत्मा, सः मिथ्या। मिथ्या चेत् पक्षे प्रविष्टः, तर्हि तत्र हेतुना भाव्यम्। अहमर्थे विशिष्टे आत्मनि, सम्यक् ज्ञातव्यं, शुद्धः आत्मा न मिथ्या, विशिष्टः आत्मा मिथ्या, विशिष्टरूपेण मिथ्या इत्यर्थः। तर्हि अहमर्थः पक्षे प्रविष्टः, पक्षे प्रविष्टे अहमर्थे विशिष्टात्मनि ज्ञातृत्वमेव खलु अस्ति, सः ज्ञाता खलु भवति, न तु अज्ञातृत्वम् इति कृत्वा, अज्ञातृत्वरूपो हेतुः ज्ञातृभिन्नत्वं तत्र नास्ति इति कृत्वा असिद्धिः इति वदति। तदेव उक्तं, त्वन्मते पक्षे निक्षिप्तस्यैव अहमर्थस्य ज्ञातृत्वात् तत्र असिद्धेः इति। अहं ज्ञाता इत्येवं प्रतीयमानः विशिष्टः आत्मा, आत्मा अत्र अहमर्थः, तत्र ज्ञातृत्वमस्ति। किं प्रमाणम्? अहं ज्ञाता इति प्रतीतिरेव प्रमाणम्। एवञ्च ज्ञातृत्वविशिष्टे आत्मनि अज्ञातृत्वरूपो हेतुर्न स्यात् इति व्यभिचारो नासिद्धिः। शुद्धात्मनि व्यभिचारश्च भवति, शुद्धः आत्मा मिथ्या न। तर्हि मिथ्यात्वाभाववति
शुद्धात्मनि ज्ञातृत्वमस्ति वा? नास्ति। तर्हि ज्ञातृभिन्नत्वमस्ति इति कृत्वा मिथ्यात्वाभाववति शुद्धे आत्मनि अज्ञातृत्वरूपहेतोः सत्त्वाद् व्यभिचारा इति। तदेव उक्तं शुद्धात्मनः अज्ञातृत्वेन तत्र व्यभिचाराच्च इति कृत्वा दोषद्वयम् उक्त्वा अज्ञातृत्वं जडत्वम् इति पक्षः खण्डितः। अस्तु, द्वितीयं पक्षं स्वीकुर्मः, अज्ञानत्वम् इति। अज्ञानत्वं ज्ञानभिन्नत्वं जडत्वं तत्र निराकरणं क्रियते। नापि द्वितीयः वृत्त्युपरक्तचैतन्यस्यैव ज्ञानत्वेन केवलायाः वृत्तेः केवलस्य चैतन्यस्य च अज्ञानत्वेन वृत्तौ असिद्धिपरिहारेऽपि चैतन्ये व्यभिचारतादव स्यात् इति। व्यभिचारदोषो भवति कथम् इत्युक्ते किमुक्तं हेतुः हेतोस्वरूपम् अज्ञानत्वम्। अज्ञानत्वं नाम ज्ञानभिन्नत्वं। तर्हि ज्ञानं नाम किमित्युच्यतां? किं नाम ज्ञानं? ज्ञानशब्दवाच्यार्थः कः इति पृष्टे अद्वैतिना वक्तव्यं वृत्त्युपरक्तचैतन्यं ज्ञानं, वृत्तिविशिष्टचैतन्यं ज्ञानम् इति वक्तव्यं। केवलं चैतन्यं ज्ञानं न, यतः ज्ञाधातोः वाच्यार्थः खलु ज्ञानं। कुत्र जानाति इति प्रयोगः कुत्र? कुत्र? जन्यज्ञाने एव प्रयोगः। नित्यज्ञाने जानाति इति प्रयोगो नास्ति, ज्ञानम् इति शब्दप्रयोगो नास्ति। तस्मात् वृत्त्युपरक्तचैतन्यस्यैव ज्ञानत्वं, वृत्तिविशिष्टचैतन्यं ज्ञाधात्वर्थः इति वक्तव्यं ज्ञानम्। एवञ्च वृत्त्युपरक्तचैतन्यभिन्नत्वम् अज्ञानत्वम् इति आगतम्। इदं वृत्त्युपरक्तचैतन्यं चैतन्यस्य ज्ञानत्वेन केवलावृत्तिः ज्ञानं भवति वा? केवलावृत्तिः ज्ञानं न भवति। तस्मात् केवलायां वृत्तौ अज्ञानत्वमस्ति, केवलावृत्तिः ज्ञानं न इति कृत्वा केवलायां वृत्तौ अज्ञानत्वरूपहेतुरस्ति, तदपेक्षते च। यतोहि केवलायाः वृत्तेः मिथ्यात्वं साधनीयं, केवलावृत्तिः पक्षे प्रविष्टा, तत्र हेतुः अपेक्षते, अस्ति, कोऽपि क्लेशो नास्ति, सम्यक् जातं। परन्तु ते समानन्यायेन केवलस्य चैतन्यस्यापि ज्ञानभिन्नत्वमागतं। केवले चैतन्ये मिथ्यात्वं नास्ति, तस्मात् मिथ्यात्वाभाववति केवले चैतन्येऽपि अज्ञानत्वमागतम् इति कृत्वा व्यभिचारः इति उक्तम्। इदमेव उच्यते वृत्त्युपरक्तचैतन्यस्यैव ज्ञानत्वेन केवलायाः वृत्तेः केवलस्य चैतन्यस्य च अज्ञानत्वेन वृत्तौ असिद्धिपरिहारेऽपि। वृत्तौ सम्यगेव, वृत्तौ दोषो न जातः, वृत्तिः वृत्तौ अज्ञानत्वम् अपेक्षते तदस्ति, परन्तु समानन्यायेन चैतन्येऽपि अज्ञानत्वम् आगतम् इति कृत्वा चैतन्ये व्यभिचारतादव स्यात् इति। नापि तृतीयः अनात्मत्वं वा अनात्मत्वं वा जडत्वम् इति पक्षः, आत्मभिन्नत्वं जडत्वम् इति वक्तव्यं। तत् सम्यग् वा इत्युक्ते न, आत्मत्वस्यैव निरूपयितुं शक्यत्वात्। किम् आत्मत्वं नाम? आत्मभिन्नत्वं जडत्वम् इति खलु उक्तम्। आत्मभिन्नत्वं नाम किम्? आत्मत्वावच्छिन्नप्रतियोगिताकभेदवत्वम्, इदमेव आत्मभिन्नत्वं। तर्हि प्रतियोगितावच्छेदकं किम्? आत्मत्वं। तत् निरूपणीयं खलु प्रथमतः, प्रतियोगितावच्छेदकम् अज्ञात्वा भेदः निरूपयितुं न शक्यते। तस्मात् किं नाम आत्मत्वम् इत्युच्यतां? तदा आत्मत्वावच्छिन्नभेदवत्वं वयम् अवगच्छामः। किं नाम आत्मत्वम् इति वक्तव्यं? तदेव निरूपयितुं न शक्यते, आत्मत्वस्यैव निरूपयितुम् अशक्यत्वात्। कथं, किमर्थं निरूपयितुं न शक्यते इति? तर्हि निरूप्यताम् आत्मत्वं किं, जातिर्वा? न, तद्धि न जातिविशेषः। त्वया आत्मनः एकत्वं स्वीकृतम्, एकव्यक्तिवृत्तिः धर्मः जातिर्न भवति, यथा आकाशत्वं। तद्वत् आत्मनः अद्वैतमते एकत्वात् आत्मत्वं जातिर्न भवति इति। तदा अद्वैती वदति, भोः एवं न, विशिष्टात्मनां भेदाः भेदो वर्तते। शुद्धस्य आत्मनः एकत्वेऽपि विशिष्टेषु आत्मसु चैत्रात्मा मैत्रात्मा इत्येवम् अनेके असङ्ख्याः आत्मानः अस्माभिरपि व्यवह्रियन्ते। तत्र च अनेकत्वं वर्तते इत्येवम् आत्मत्वं जातिः इति वक्तुं शक्यते वा इत्युक्ते न, वस्तुगत्या न वक्तव्यं। यतोहि औपाधिकभेदमादाय तत्र विद्यमानस्य धर्मस्य जातित्वं यदि वक्तुं शक्यते तर्हि आकाशत्वस्यापि उच्यतां, घटाकाश मठाकाश इत्येवम् आकाशेषु औपाधिकभेदं स्वीकृत्य आकाशत्वं जातिः इत्युच्यतां, नोच्यते खलु। किं कर्तुं, किञ्चित् कर्तुं शक्यते, यतोहि तत्र आकाशे यः भेदः सः प्रातिभासिको भेदः।
अत्र तु व्यावहारिको भेदः आत्मनीयः भेदः सः व्यावहारिको भेदः एवञ्च यत्र व्यावहारिकभेदवन्तः धर्मिणः लभ्यन्ते तद्वृत्तिजातिः तद्वृत्तिधर्मः जातिः इति वक्तुं शक्यते इति अनेनाभिप्रायेण उच्यते विशिष्टात्मनां भेदेऽपि अस्तु स्वीकुर्मः विशिष्टानाम् आत्मनां भेदो वर्तते तस्मात् विशिष्टेषु आत्मसु विद्यमानो विद्यमानम् आत्मत्वं जातिः इति वक्तुं शक्यते इत्युच्यते चेदपि कः अन्यः दोषो वर्तते विशिष्टात्मनां भेदेऽपि तेषां पक्षकुक्षिनिक्षिप्तत्वात् पक्षान्तर्गतत्वात् इत्यर्थः पक्षकुक्षिनिक्षिप्तत्वात् कुक्षिः इत्युक्ते उदरं पक्षस्य उदरे इदं निक्षिप्तमस्ति पक्षे अन्तर्गतम् इत्यर्थः के विशिष्टात्मानः विशिष्टान् आत्मनः स्वीकृत्य चैत्रात्मा मैत्रात्मा इत्येवं विशिष्टात्मानं विशिष्टात्मनः आदाय विशिष्टात्मनः द्वितीयाबहुवचनं विशिष्टात्मनः आदाय आत्मत्वं जातिः इति कथञ्चित् भवता निरूपणीयं तर्हि किं जातम् आत्मत्वावच्छिन्नभिन्नत्वं तत्र नास्ति आत्मत्वमेव वर्तते विशिष्टेषु आत्मसु आत्मत्वमेव खलु अस्ति ते च पक्षे वर्तन्ते तर्हि आत्मत्वावच्छिन्नभिन्नत्वं तत्र अस्ति वा नास्ति आत्मत्वमेव वर्तते तस्मात् पक्षीभूतेषु विशिष्टात्मसु आत्मभिन्नत्वरूपो हेतुर्नास्ति आत्मत्वावच्छिन्नत्वमेव अस्ति न तु आत्मत्वावच्छिन्नभिन्नत्वम् इति कृत्वा हेतोः असिद्धिः स्यात् नाप्यानन्दरूपत्वम् इदमपि उक्त्वा समापयामि यतः पूर्वपक्षनिरूपणं समाप्यते तेन आत्मत्वं नाम किं जातिः इति मास्तु आत्मत्वं नाम आत्मनि विद्यमानः कश्चन धर्मः आनन्दरूपत्वम् आत्मत्वम् इति आनन्दरूपत्वमेव आत्मत्वम् इति स्वीकुर्मः तदानीम् उच्यते वैषयिकानन्दे तद्व्यतिरेकस्य हेतोरपि असिद्धेः आत्मत्वमेव आत्मत्वं नाम आनन्दरूपत्वम् इति उच्यमाने आनन्दरूपभिन्नत्वं जडत्वम् इति आयाति जडत्वं नाम आनन्दरूपभिन्नत्वं तर्हि वैषयिकानन्दे हेतुर्न स्यात् वैषयिकानन्दः मिथ्या वैषयिकानन्दः भोः वैषयिकानन्दो नाम विषयसम्बन्धेन जायमानः आनन्दः लौकिकानन्दः सः मिथ्या तर्हि पक्षे तस्य स्थितिरस्ति तत्र वैषयिकानन्दे आनन्दरूपत्वमस्ति वा आनन्दरूपभिन्नत्वमस्ति वा आनन्दरूपत्वमेव अस्ति तस्माद् आनन्दरूपभिन्नत्वभिन्नत्वं हेतुः नायाति न आगच्छति इति कृत्वा वैषयिकानन्दे तद्व्यतिरेकस्य हेतोरसिद्धेः तद्व्यतिरेको नाम आनन्दरूपभिन्नत्वभिन्नत्वं तद्व्यतिरेकः आत्मत्वम् आनन्दरूपत्वम् आत्मभिन्नत्वं जडत्वं तर्हि आत्मभिन्नत्वं नाम किम् आनन्दरूपभिन्नत्वं वैषयिकानन्दे आनन्दरूपत्वमेव अस्ति न तु आनन्दरूपभिन्नत्वम् इति कृत्वा पक्षीभूते वैषयिकानन्दे हेतुर्न स्यात् हेतोरसिद्धेः तस्याप्य आत्मत्वे इति अस्तु सिद्धान्ती कदाचित् वदेत् वैषयिकानन्दोऽपि आत्मैव वैषयिकानन्दोऽपि आत्मैव इति वैषयिकानन्दस्य आत्मभिन्नत्वं मास्तु वैषयिकानन्दोऽपि आत्मैव अस्य महतो भूतस्य एतानि मात्रामुपजीवन्ति इति श्रुतेः वैषयिकानन्दोऽपि आत्मैव किमर्थं व्यावर्त्यते इति उच्यते चेत् तर्हि मिथ्यात्वं नास्ति तत्र तर्हि को दोषः तस्याप्यात्मत्वे अज्ञानपक्षोक्तदोषः प्रसञ्जनीयः अज्ञानपक्षे कः दोषः वैषयिकानन्दोऽप्यात्मा इत्युच्यते चेत् भिन्नत्वं न स्यात् शुद्धानन्दे शुद्धानन्दे भिन्नत्वमागतं शुद्धानन्दे भिन्नत्वमागतम् इति कृत्वा मिथ्यात्वाभावति शुद्धानन्दे वैषयिकानन्दे विद्यमान आनन्दरूपत्वं तद्भिन्नत्वमागतम् इति असिद्धिः स्यात् एवमेव खलु अयमेव दोषप्रसञ्जनीयः इति न तथा न वैषयिकानन्दस्यापि आत्मत्वं स्वीकृत्य मिथ्यात्वाभावः उच्यते इति खलु आशयः वैषयिकानन्दोऽपि आत्मा आत्मत्वं तत्रापि अस्ति इति स्वीकृत्य तस्यापि मिथ्यात्वाभावः उच्यताम् इति खलु आशयः तर्हि केवल आनन्दाकारवृत्तेः
आत्मनश्च आनंदत्वं नास्ति इति आयाति। अयमेव अज्ञानभक्तो पक्षोक्तदोषः इति कृत्वा वृत्तौ असिद्धिपरिहारेऽपि आत्मनि चैतन्ये किं व्यभिचारो भवत्येव इत्युक्तं खलु, तद्वदेव अत्रापि आयाति। केवल आनन्दाकारवृत्तेः इदानीम् इत्युक्ते आनन्दत्वं कुत्र अस्ति? आनन्दाकारवृत्त्यवच्छिन्नचैतन्ये एव आनन्दत्वमस्ति। आनन्दाकारवृत्त्यवच्छिन्ने आत्मन्येव खलु आनन्दत्वमस्ति। तर्हि केवल आनन्दाकारवृत्तौ आनन्दत्वमस्ति वा? नास्ति। यथा केवल वृत्तौ ज्ञानत्वं नास्ति, तद्वत् केवल आनन्दाकारवृत्तौ आनन्दत्वं नास्ति इति स्थिते केवलचैतन्येऽपि आनन्दत्वं नास्ति इति तुल्यमायाति। किन्तु आनन्दत्वं कुत्र अस्ति? आनन्दाकारवृत्तिविशिष्टचैतन्ये एव आनन्दत्वमस्ति। आनन्दाकारवृत्तिविशिष्टचैतन्ये एव आनन्दत्वमस्ति इति कृत्वा केवलवृत्तौ यथा आनन्दत्वं नास्ति तथा केवलचैतन्येऽपि आनन्दत्वं नास्ति इति आयाति। तर्हि आनन्दरूपभिन्नत्वरूपो हेतुः तत्र आगच्छति। तथैव मया उक्तम्, आनन्दरूपभिन्नत्वमेव तत्र केवलचैतन्ये आगतम् इति कृत्वा मिथ्यात्वाभावति केवलचैतन्ये आनन्दरूपभिन्नत्वरूपजडत्वहेतोस्सत्वाद्व्यभिचारः इति भावः। इत्येवं पूर्वपक्षे समाप्ते सिद्धान्तः श्वः निरूप्यते, अद्य उपसंहरामि। श्रीगुरुभ्यः श्रीगुरुभ्यो नमः। ॐ तत्सत्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते